हरि ओ। विष्णोरस्मान् पदाब्जे कृतनिवसतयः पांसवः पावयन्तु श्रीमन्तः श्रीकवर्यां कुसुमसुनिचये पूरयन्तः परागान् लालाट्यां लेखिकायाम् अजनिपवनयो रक्षतान् निक्षिपन्तः पौनःपुन्येन शुद्धिं हरशिरसि नते जाह्नवीं जोषयन्तः कीदृश्यस्तेषु वाचः क्व च कथमथवा कस्य वाधिक्रियेरन् अब्धौ स्रोतस्तरङ्गा इव च गुरुगिरो यद्गुणौघे स्खलन्ति दद्युः खद्योतपोताद्युतिमतितनवः तत्र किं यत्र राजा मध्याह्नार्के समग्रोग्लपित इव कृतो निग्रहश्च ग्रहाणाम् यात्रापात्रं पयोधाविव नयसमये मण्डलं वाण्डकोशे रक्ताङ्गस्य व्रजेव दिवसकररुचां कोरकं कैरवस्य यज्ञाने भाति कृष्णं जगदति विशदे नित्यनिर्दोषविद्याम् आद्यां पद्मालयां तां हरिचरणरजोरागिणीं जोषयाम लक्ष्मीरक्षीणदीक्षा गणयितुमनुपक्रान्तसंविद्गुणानाम् आनन्त्यानि स्वभर्तुः पदकमलकनिष्ठाङ्गुलीसन्नखस्य पश्यन्ती सन्ततं सा नवनवसुविशेषोपलम्भेन तत्तत् काले कौतूहलाब्धौ सुमहति गहने गाघमानावतान्नः चक्षाणा सौक्ष्म्ययोगाद् युगपदगणितानीक्षितुं दक्षिणाक्षी पश्यत्यद्यापि नान्तं नयनहृदययोर्हारिणां हन्तु नोघम् कालादस्मादनादेः न च किल कलयिष्यत्यनन्ताच्च हन्त स्वान्तः सन्तोषिणी या निखिलगुणलयेषून्मिषन्ती परान्ते वेत्ता वक्ता विवेक्ता विविधगुणगणापूर्णमेकैकमेषां को वा कार्ष्ण्यात् कवीन्द्रः क इव च कलयोक्तक्रमोन्नेयकानि अङ्गान्यङ्गीकरिष्णुर्मनसि वचसि वा यो हि कल्पान्तकालक्रान्ताण्डोल्लोलकल्लोलिनि सलिलनिधौ सज्जते मज्जनाय वाग्भिः वर्याभिरग्र्याग श्रुतिपदविदिता ब्रह्मवायुसुपर्णः शेषेशाद्याः सुरेशा जनिशतवृतया भागवत्या च भक्त्या देव्या दत्तावलम्बाः कथमपि करुणावारिराशौ रमेशे त्वं शांशे स्प्रष्टुमीशास्तदिह तदितरे केनु कल्पा वयं के अप्येवं हन्तधार्ष्ट्यात् कतिपयपदकैः ईड्यपादस्य पांसून् अस्माभिः स्थावयन्तु इत्यलम् अमलमतीनन्वियां तानवन्यां भावं भावं सुभीतो भवगतिभिरहं मोहमोक्षेमिवक्षन् कारं कारं सपर्यां परमपदमदः संविभिः सन्
विविक्षन् पादः सादं सदानो दरयतु सहरेर्यो बलेः कालनेच्छावर्धिष्णोरूर्ध्वमुत्थः सपदि नखमुखेनाण्डखण्डं जखान आयान्त्या स्वस्रवन्त्या स्वतलकिसलयज्योत्स्नया व्यापविश्वं वर्ण्यम्भोभिः विलिम्पन्निव भुवनमहाभित्तिमत्यापफाल पान्त्वस्मां स्तार्क्ष्यकेतोः पदनखमणयो यत्र चित्रायमाणाः सौपर्ण्यः चित्रवर्णाः प्रतिकृतय इति भ्रान्तिमायन्ति भान्त्यः प्रायश्चित्तं चिकीर्षुः बहुगुणमधिकातिक्रमाशङ्कयाम्घः संहर्तुः पादमूलं स्वयमिह दशभिः मूर्तिभिः सोऽवतीर्णः हृद्यं तच्चिन्तयामः परमपदयुगं साधु यत्सन्निधानात् अत्युद्रिक्तोरुकान्तेर्नखमणिनिकरान् निष्कळङ्केन्दुजालात् निष्ट्यूतोर्चिष्कलापो हृदयवरकमुद्दीपयेद्ध्वान्तमन्तः कृन्तेद्भिन्देच्च तापं भयमुपशमयेद् दर्शयेदाशु तत्त्वम् चीर्णं पुण्यं सुतीर्णं व्रजिनम् अवजिताशत्रवक्षेत्रजायैः हृत्पद्मं तत्पदाब्जद्युतिभिरहरहः क्षाल्यते क्षोदिताघैः धन्यैः विन्यस्यमाने मनसि मुनिजनैः स्वार्जितं कर्म भर्म स्वोयोजालोज्ज्वलेऽस्मिन् ज्वलन इव विशुद्ध्यर्थमध्यर्पयामः नित्योपास्त्यादराभ्यागतगिरिशमुखेदारदैत्यारिवार प्रारब्धोरुप्रणामावसरवितरणे प्रीतिहेतोश्च चाल यावत्तावत् स्वधर्माचरणतरमारम्यपादग्रलीला सिञ्जन्मञ्जीरमञ्जुध्वनिपरिचरितः पातु मां विष्णुपादः दिध्यासोर्ध्वान्तघातोपहितनिजमघः संभृतस्तम्भशोभां बिभ्राणे निघ्नतां न स्मरणसरणिका विघ्नमीशस्य जङ्घे श्रीमज्जानुप्रभा मुङ्मणिमुकुरशिरःशेखरे श्रीकराभ्याम् आरोप्याङ्कं विपङ्कं परिमृदुमृदिते शेषपर्यङ्कतोये सौन्दर्यं सौकुमार्यं बलमतिबहुलं तेजवोजःप्रतापः तारुण्यं चेत्यमीशामहमहमिक एवाति संबाधयोगात् अन्तःपूर्तेर्द्रघिष्ठावपि परिमृदुलौपीवरौ दारितारेः ऊरु दूरीक्रियास्तां दुरितमरमधीमे दुरं मे दुरन्तं शुद्धिं बुद्धेः विदध्यात् गुरुजनकजगद्दीपदीप्तान्तरीयाश्लिष्यत् कौशेयपीतांशुकवलनलसत्काञ्चनोद्दामकाञ्ची निष्टप्तस्निग्धहेमाचलकटकतटास्फालना स्फारपूर त्वङ्गद्बालातपान्तप्रतिघटिततटित्कोटिमालोज्ज्वलानः निम्नोनाभिः सुवृत्तस्तनुरितिगणनाकागुणानाम् अणूनां विष्णोः विश्वैकनीडं
நளினமிதமுதைதுத்வமத் ரோச்சிரோகம் யஸ்மாத் யஸ்மின்னலீகஹ ஸ்ருதிபிரபிருவன் ब्रह्मनारायणाख्यं नित्यानंदोरु संवित् सदवयवमदो वेद्यते यत्र चित्रं मुक्ताग्रण्यावलीनां अभिमतवसतिस्तासु चानुप्रविष्टं स्वैरं बन्धेन बद्धं विमलसुखचितास्वेन चापि स्वतंत्रं निर्दोषं दोषपुञ्जप्रसविगुणजुषां निर्गुणं सद्गुणाढ्यं सर्गेऽपि ग्रस्तविश्वं तनुमहदुदरं पातु नश्चित्रमित्थम् लक्ष्म्या वक्षश्रितायाः प्रतिकृतिभिरिहाध्यासनेनोल्लसन्त्याः लोलन्त्यान्दोलिकेव क्षणरुचिरुचिरैरञ्जितार्था तदुस्रैः मुक्तामाला विमुक्तद्रुहिणगणतनुर्नित्यमुक्तस्य कण्ठे भक्त्यासक्ता विमुक्त्यै भवतु भवभयाद्भूयसो भावितानः ध्येयं धीरैश्चिरं तद् विकटमणिशिलामण्डलोद्भासि वक्षो यस्मिन् विस्मापयन्ति भुवनमतुलया लीलयोल्लासिनी श्रीः यस्या अस्येन्दुकान्त्या विमलविततया न्यकृतश्चक्रपाणेः प्रोद्यत्प्रद्योतनौघं द्युतिभिरभिनुदन् कौस्तुभः कण्ठवेशः सर्वाङ्गीणोऽङ्गरागः परिमळसुरभिः सुन्दरश्चन्दनाद्यैः मुक्तामाला च लक्ष्मीः स्वयमतिललिता रत्नराजश्च राजन् निस्तापं नित्यभद्रं स्वदससुरभि च श्रीपतेः बाहुमध्यम् लोकप्रेक्षाभयाद्वा वृणत बहुगुणं स्वात्मशोभेच्छयाव दीर्घाः पीनाः सुवृत्ताः महितमणिमयैर्भूषणैः भासुराये लोकातीतास्त्रिलोकी पितुरतिरुचिराश्चक्रशङ्खादि चिह्नैः आक्रान्ताः कान्तिमन्तः प्रियतमकमलाभोगभाजो भुजास्ते भूम्नो भक्तान् विभूतिं स्वसदृशमभया भाजयन्तो जयन्ति जह्यादम्हांस्य सख्यान्युपहतमिहिर प्रग्रहोऽग्रां शुचक्रं दद्यात् सद्यः सुविद्यां विधुधवडरुचिः प्राञ्चितः पञ्चजन्यः हृद्यां विद्यां विनुद्याद् दितिसुतदलनी नो गदा दुर्मदारेः पद्मं पद्मामुखश्रीनिशमनमुकुराकारि कुर्यात् सुखानि उन्नम्रस्कन्धपर्याकलनपरिलसच्छश्वदम्लानमाला व्यालोलदिव्यदीव्यन्मधुकरनिकरानुक्तिकुलाकलोनः दूरीकुर्यादविद्याकृतमतिविकृतं भूषिता कल्पजातश्री बाह्वाश्लेषवेशाच्युतगलगलितो वेदनादो गभीरः पूर्णानन्तामलेन्दुप्रकरमतिशयानस्य कान्त्या मुखेन्दोः सौभाग्यं भाग्यदेव्याः स्वभिमतकमितुर्वर्ण्यते किं विविच्या यः संस्मृत्यैव तापान् प्रजगति जनता यत्र सङ्गादसङ्गे मङ्गल्याङ्ग्या मनोज्ञं
मुखकमलमभून्मङ्गलैकप्रसूतिः वन्दे विष्णोः मुखाब्जं मणिमकरचलत्कुण्डलोल्लासिगण्डं चारुभून्नम्रनासं सरसिजनयनं ताम्रकम्राधरोष्ठम् उन्मीलत्कुन्दवृन्दद्युमतिशयतश्चोल्लसन्त्या हसन्त्या मज्जन्त्या वाधरोष्ठारुणिमनिरुचिरं दन्तपङ्क्त्यन्तकान्त्या आनन्दं सन्दधानो हृदि मदमदयं मन्दयन्निन्द्रियाणां तन्वन्दान्तिं दुरन्तं दुरितदरदुहं द्रावयन् दोषराशिं कैवल्यं द्योतयन् स्वं दिवसमनुसतां दासतां दर्शयन्नो मौकुन्दो मन्दहासो दिशतु कृतदयो वन्दितः स्वापरोक्ष्यम् सुव्यक्तोद्रिक्तभक्तिप्रसरभरनमन्नाकिलोकावलोक प्रोद्यत्प्रौढानुकम्पापरवशविशदव्यञ्जिताणु स्मितेन्दोः निर्यन्निरोध नानामुखसुखरमयूखोत्करोत्काश्यमानैः साकं पीयूषपूरैः सुखयतु सुजनैः मां जगज्जन्मभूमिः यस्मादास्माकमित्रादमितमहिमतो हृष्यतो रुष्यतो वा लोकाः पुष्यन्ति शुष्यन्त्यपि खलु निखिलाः साकमाकं परस्य सोऽयं सोपानभूमिः विधिभवविभवोद्भावयित्र्याः सवित्र्याः स्रष्टॄणां दृष्टिपाते जगति जनिमृतेर्मोक्षहेतुः कटाक्षः कृष्णात्मानः सुवक्र विलुलिततिलकालोकभर्तुः परस्त्रीवक्त्रामर्शात् विवर्णा गुरुपितुरलका उत्तमाङ्गाश्रयानः ध्याताश्चेतो विशुद्धिं विदधति तदिदं नैव चित्रं नमस्तच्चूडारत्नाय रम्यद्युतिनिकरसमापूरिताशामुखाय स्वान्ते स्वान्ते वसन्त्याः विहितकलिमलोपारमाया रमायाः भर्तुर्भर्तुर्गुणानां स्थिरतरतरुणश्रीधरायाधरायाः स्वोरुं स्वोरुं कुरूणामपि मम कृतसम्मोददानो ददानो दद्या दद्याच्युतो मे सुमतिमिह सतां सम्प्रदाय प्रदाय पूर्णप्रज्ञस्य साक्षादपि निजगुणतः श्रीमदानन्दतीर्थप्राज्ञाचार्यस्य शिष्यः स्तवमिति कृतवांस्तत्प्रसादावलम्बात् तेन त्रैविक्रमेण प्रणिहितकरणः स्तौतीयस्तं सुभक्तः तस्मै स्वामी रमेशः प्रदिशतु विशदां दृष्टिमिष्टां च भक्तिम्